पाद्यं शुद्धाय कल्पये श्रेष्ठो आजातस्य रुद्रश्रिया शिवस्तमस्तवसाः मज्जबाहो पश्चिनः वारमं हसस्वस्ति विश्वाः अवे एतेरपसो योधे श्रीशिवकुमारगुरवे नमः पाद्यं समर्पयामि तापत्रयं दिव्यं परमानन्दलक्षणं पत्रे निर्मुक्ते तवाभ्यं कल्पयाम्यहं मात्वा आरत्रचक्रधा मानवो अभिर्मादुश्चते शतमासो होते मनो अभिरामत्वयते शचेभिर्विषक्तमन्त्वामि शचाक्षणो मे श्रीशिवकुमारगुरवे नमः हस्तयोः अर्घ्यमर्घ्यं समर्पयामि वेदानामपि वेदाय देवानां देवतात्मने आचमनं कल्पयामि शुद्धानां शुद्धिहेतवे अवेहिर्मभिर्हवते यो अभिभ्यवस्तु मे हेभे रुद्रं दिशेयानुरोदरस्वभो मानो अस्ये भक्तो सुशिक्रो हरेरदन्मनाये श्रीशिवकुमारगुरवे नमः कामुके आगमनीयं समर्पयामि सर्वकालस्य हेनाय परिपूर्णसुखात्मने मधुपर्कं महादेव कल्पयामि प्रसीद मे मधुवातारुतायते मधुक्षरन्ति सिन्धवः सन्तोषधीः मदनक्तमुतोषसो मधुमत्पातिलकुम्रजः मदद्यौरस्तु नः पिता मधुमानो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माद्दीर्घावो भवन्तु नः श्रीशिवकुमारगुरवे नमः मधुपर्केण स्नापयामि परमानन्दबोधाद्भोनिमग्ननिधमूर्तये साङ्गोपाङ्गमिदं स्नानं कल्पयामि प्रसीद मे उन्माममन्तर्षभो मरुत्वान् लक्ष्मीयसानाथमानं रणे एव छायामर्पाश्रियाभिवासेयं रुद्रस्य सुन्दं श्रीशिवकुमारगुरवे नमः स्नानं समर्पयामि भवाभाजस्य संघते श्रीशिवकुमारगुरवे नमः क्षीरेण स्नापयामि ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्भगोधिपतिर्चमन्मा शिवो मे अस्तु सदा शिवो ॐ आप्यायस्व समेतते विश्वतः सोमहर्ष्णियं भवाभाजस्य संघते श्रीशिवकुमारगुरवे नमः क्षीरेण स्नापयामि ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे हस्तु सदा शिवो ॐ शुद्धोदकेन स्नापयामि ॐ आप्यायस्व समेतते विश्वतः सोमहर्ष्णियं भवाभाजस्य संघते श्रीशिवकुमारगुरवे नमः क्षीरेण स्नापयामि ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे हस्तु सदा शिवो ॐ शुद्धोदकेन स्नापयामि ॐ आप्यायस्व समेतते विश्वतः सोमहर्ष्णियं भवाभाजस्य संघते श्रीशिवकुमारगुरवे नमः क्षीरेण स्नापयामि ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे हस्तु सदा शिवो ॐ शुद्धोदकेन स्नापयामि ॐ आप्यायस्व समेतते विश्वतः सोमहर्ष्णियं भवाभाजस्य संघते श्रीशिवकुमारगुरवे नमः क्षीरेण स्नापयामि ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे हस्तु सदा शिवो ॐ शुद्धोदकेन स्नापयामि रावणाहतानिशं देष्णारश्वस्य वाजिनः सुरभिनामुदाकरत्प्राणायोगं शिवारिषतो श्रीशिवकुमारगुरवे नमः ॐ तदिग्रावणाकरालिशं देष्णारश्वस्य वाजिनः सुरभिनामुदाकरत्प्राणायोगं शिवारिषतो श्रीशिवकुमारगुरवे नमः स्नापयामि तत्तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो
रुद्र प्रचोदयात् स्नापयामि ॐ शुक्रमसे ज्योतिरसि तेजोसि देवो वत्सवितोत्पुनाकच्चिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः शेष्वकुमारगुरवे नमः कृतेन स्नापयामि ॐ शुक्रमसे ज्योतिरसि तेजोसि देवो वत्सवितोत्पुनाकच्चिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः शेष्वकुमारगुरवे नमः कृतेन स्नापयामि शुक्रमसे ज्योतिरसि तेजोसि देवो वत्सवितोत्पुनाकच्चिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः शेष्वकुमारगुरवे नमः कृतेन स्नापयामि घोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते हस्तरुद्ररूपेभ्यः ॐ शुद्धोदकेन स्नापयामि मधुवाताये मधुक्षरन्ति सिन्धवः मात्रेण सन्तोषधे मधुरक्तमदोषसावधुमत्वातिरघुम्रजः मधुद्यौरस्तुनान्विता मधुमानो वनस्पतिर्मधुमागुम्वस्तु सूर्यः मा दीर्घावो भवन्तु नः शेष्वकुमारगुरवे नमः मधुना स्नापयामि वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो बलान्मनाय नमः ॐ शुद्धोदकेन स्नापयामि स्वादोपवस्वदिव्याय जन्मने स्वाधुरिन्द्राय स्वामेतु नाम्ने स्वाधुर्मित्राय वरुणाय वायवे बृहस्पतये वधुमारुमदाभ्यः श्रीशिवकुमारगुरवे नमः शर्करया स्नापयामि सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमोद्भवोद्भवाय नमः ॐ शुद्धोदकेन स्नापयामि शेष्वकुमारगुरवे नमः कदलीफलरसेन स्नापयामि ॐ शुद्धोदकेन स्नापयामि ततः अश्विने पवमानदेजवो दिव्याः सृक्षन्पयसाधरीमणे तां दर्शयस्तावेरिरसृक्षयेत्वा आर्द्रन्द्रशिशाणवेदसः श्रीशिवकुमारगुरवे नमः द्राक्षारसेन स्नापयामि ॐ शुद्धोदकेन स्नापयामि आक्रान् समद्रा प्रथमे विधर्मं जनयन् प्रजा भुवनस्य राजा वृषा पवित्रे अधिसा नो हव्ये बृहस्सोमो वादुरे स्वानयिन्दुः श्रीशिवकुमारगुरवे नमः गोलेन शुद्धोदकेन स्नापयामि अक्षतर्प्रभाजनोगत्या सोमासो अश्वया श्रीशिवकुमारगुरवे नमः कर्पूररसेन स्नापयामि शुद्धोदकेन स्नापयामि ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् शेषवकुमारगुरवे नमः ईश्वरसेन स्नापयामि गोलेन शुद्धोदकेन स्नापयामि वाको वा इधमा संसर्ग
इदमेव सत्प्रजापतिरेत पुष्करपर्णे समभवत तस्यान्तर्मनसि कामः समवर्ततम इदगं सुधेयमिते श्री शिवकुमार गुरवे नमः नारिकेलरसेन स्नापयामि मूलेन शुद्धोदकेन स्नापयामि ॐ पवित्रं ते वेदतं ब्रह्मणस्पते प्रवर्धात्राणि कविश्च विश्वतः अतत्तदनामो हस्तते शदासयद्वहं तस्समाशता श्री शिवकुमार गुरवे नमः आम्रोदकेन स्नापयामि मूलेन शुद्धोदकेन स्नापयामि ॐ अभ्यञ्जन्याय यथापाकमे वैनाम्रेणाते श्री शिवकुमार गुरवे नमः सुगन्धतैलेन स्नापयामि मूलेन शुद्धोदकेन स्नापयामि अन्नं ब्रह्मेति विनात् अन्नाद्यैव कल्पिमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ते अन्नं प्रयच्छन्ति श्री शिवकुमार गुरवे नमः परमान्नेन स्नापयामि ॐ शुद्धोदकेन स्नापयामि शाश्वतं शान्तं चैतन्यं चित्स्वरूपकं चिदङ्गं वृषभाकारं चिद्भस्मं लिङ्गधारणम् अग्निरिति भस्मा वायुरिति भस्मा जलमिति भस्मा स्थलमिति भस्मा व्योमेति भस्मा भस्मेति भस्मा सर्वैर्भवानिति भस्मा इत्येतानि चक्षुगुंषि भस्मानि श्री शिवकुमार गुरवे नमः भस्मोदकेन स्नापयामि मूलेन शुद्धोदकेन स्नापयामि श्रीरुद्रस्य प्रश्नस्य अनश्चन्दः घोरदर्शिः सङ्कर्षणमूर्ते स्वरूपो योऽसावादित्य परमपुरुषस्य एष रुद्रो देवता अग्निक्रतुचरमायामिश्रितायागुं चतुरुद्रे ये जपाभिषेकयोर्विनियोगः सकलस्य रुद्राध्यायस्य श्रीरुद्रो देवता एका गायत्री छन्दः तिस्रोऽनुष्टवस्तिस्रपन्तयः नष्टुभो जगत्यो श्रीपरमेष्ठे ऋषिः श्रीपरमेश्वरप्रीत्यर्थे शतरुद्री ये जपेऽभिषेके च विनियोगः अग्निहोत्रात्मने प्रजाभ्यां नमः दर्शपूर्णमासात्मने रजनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरोधसन्धात्मने नामिकाभ्यां नमः ज्योतिष्कामात्मने गणेशिकाभ्यां नमः सर्वतत्त्वात्मने करतलकरपृष्ठाभ्यां नमः अग्निहोत्रात्मने वयाय नमः
समरुद्धिश्च मे भक्तञ्च मे भक्तिश्च मे मतिश्च मे सुमतिश्च मे शिवकुमारगुरवे नमः इति द्वितीयो नवाकः ॐ नमः सहबालाय विद्याधिनः व्याधिनीनां पतये नमो नमः कण्वाय निषङ्गिने सेनानां पतये नमो नमो निषङ्गिण यशुतिमुखे तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते योनां पतये नमो नमो निचेलवे परिचरायारण्यानां पतये नमो नमः स्वताभिभ्योऽधिकागुं सद्योपश्नतां पतये नमो नमः शिवभ्योऽनः कञ्चरव्याघ्रकण्ठानां पतये नमो नमः शेषिणे गिरिचराय कुलञ्चानां पतये नमो नमः विषमभ्योदन्वादिभ्यश्च भो नमो नमः तन्मानेभ्यः प्रतिददानेभ्यश्च भो नमो नमः आयुश्चभ्यो विसृजभ्यश्च भो नमो नमः सद्भ्यो विद्यभ्यश्च भो नमो नमः सेनेभ्यः शयानेभ्यश्च भो नमो नमः स्वभ्यो जागभ्यश्च भो नमो नमः शिष्टभ्यो जावभ्यश्च भो नमो नमः सभाभ्यः सभापतिभ्यश्च भो नमो नमः अश्वभ्यश्च भो नमः ॐ शञ्च मे मयश्च मे मयञ्च मे नगामश्च मे कामश्च मे भद्रञ्च मे सवलेभ्यश्च वो नमो नमो रातेभ्यो रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः शुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यः रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्माणेभ्यश्च वो नमो नमः मन्दिष्टेभ्यो निशारेभ्यश्च वो नमो नमः शिशुभ्यो रथभ्यश्च वो नमो नमः वैष्णवेभ्यश्च वो नमो नमः शाकरेश्वरेभ्यश्च वो नमः ॐ मोक्ष मे शत्रुता च मे भयश्च मे रसश्च मे घृतश्च मे मधुश्च मे सन्धिश्च मे सपेतिश्च मे रसिश्च मे जैत्रञ्च शिपिविष्टाय नमो मेरुस्तमाय चेशुमते नमो रस्वाय च वामनाय नमो बृहते च वर्षीयसे नमो रुद्धाय च संवृध्वने च नमो प्रियाय च प्रथमाय नमो आशवे च धीराय नमः शीघ्रियाय च शीघ्राय नमो ऊर्म्याय च वस्मन्याय नमः स्रोतस्याय च दीप्याय च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शेषञ्च मे प्रपुश्च मे श्रावञ्च मे लोहनञ्च मे अग्निश्च महापश्च मे भेरुरश्च महोषधयश्च मे
अर्थश्च महेमश्च मयितिश्च मे गतिश्च मे शिवकुमारगुरवे नमः इति पञ्चमो नवाकः ॐ नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जगन्याय च बुद्धियाय च नमः सौभ्याय च प्रतिसर्याय च नमो याज्ञाय च क्षेम्याय च नमो उर्वर्याय च कल्याय च नमः स्तोत्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च शुरताय च नमः शूराय च अविन्दते च नमो गर्भिणे च वरोगिणे च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च ॐ अग्निश्च मयुन्द्रश्च मे सोमश्च मयुन्द्रश्च मे सरस्वती च मयुन्द्रश्च मे सरस्वती च मयुन्द्रश्च मे कोशा च मयुन्द्रश्च मे बृहस्पतिश्च मयुन्द्रश्च मे मित्रश्च मयुन्द्रश्च मे वरुणश्च मयुन्द्रश्च मे त्वष्टा च मयुन्द्रश्च मे दाता च मयुन्द्रश्च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः गोप्याय च वड्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः वीर्याय च तव्याय च नमो वात्याय च लेष्म्याय च नमो वास्तव्याय च वास्वपाय च ॐ विंशश्च मे रश्मिश्च मे दाभ्यश्च मे दिपतिश्च मौपागुंशश्च मे अन्तर्याभश्च महेन्द्रवायवश्च मे वैद्रवरुणश्च महार्षिणश्च मे प्रतिभ्रष्टानश्च सारस्वतश्च मे भौष्णश्च मे वाग्देवतश्च मे आर्योजनश्च मे श्रीकुमारगुरवे नमः इति सप्तमो नवाकः ॐ नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः रुद्राय च भीमाय च नमो अग्रे मदाय च दोरे मदाय च नमो अन्त्रे च हरीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेत्याय च कोल्याय च नमः भार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च अभ्याय च नमः शिष्म्याय च वेण्याय च नमः श्रीहत्याय च प्रभात्याय च ॐ विद्मश्च मे वरिश्च मे वेदिश्च मे निष्ठेयश्च मे कृतश्च मे तमसा मेढेनुश्च मे नट्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पताम्
कर्मणे यजमानस्य कुटुम्बानामपमत्यर्नश्यतो